अथ यजुर्वेद संहितायाम् द्वादशोऽध्यायः। ओम् नृषानो रुक्मा उर्व्याव्यद्यौ दुर्मर्षमायुः श्रियेरुचानः अग्निरमृतो अभवद्वयोभिर्यदेनम् द्यौ रजनयत्सुरेताः इति द्वादशस्य प्रथमः। ओम् नक्तोषासा समनसा विरूपे धापयेते शिशुमेकम् समीची द्यावाक्षामा रुक्मो अन्तर्विभाति देवा अग्निम् धारयन् द्रविणोदाः इति द्वादशस्य द्वितीयः। ओम् विश्वारूपाणि प्रतिमुच्यते कविः प्रासाविन्भद्रम् द्विपदे चतुष्पदे विनाकमक्षत् सविता वरेण्यो नुप्रयाणमुषसो विराजति इति द्वादशस्य तृतीयः। ओम् सुपर्णोऽसि गरुत्मास्त्रिवृत्ते शिरो गायत्रम् चक्षुर्बृहद्रथन्तरे पक्षौ स्तोम आत्मा छन्दांस्यङ्गानि यजोंषि नाम सामते तनूर्वामदेव्यम् यज्ञायज्ञीयम् पुच्छम् धृष्ण्याः शफाः सुपर्णोऽसि गरुत्मान् दिवम् गच्छ स्वः पत इति द्वादशस्य चतुर्थः। ओम् विष्णोः क्रमोऽसि सपत्नः गायत्रम् छन्द आरोह पृथिवीमनुविक्रमस्व विष्णोः क्रमोऽस्यभिमातिः त्रैष्टुभम् छन्द आरोहान्तरिक्षमनुविक्रमस्व विष्णोः क्रमोऽस्य रातीयतो हन्ता जागतम् छन्द आरोह दिवमनुविक्रमस्व विष्णोः क्रमोऽसि शत्रूयतो हन्तानुष्टुभम् छन्द आरोह दिशोऽनुविक्रमस्व इति द्वादशस्य पञ्चमः। ओम् अक्रन्ददग्निस्तनयन्निवद्यौ क्षामारेरिहत् वीरुधः समैजन् सद्यो जज्ञानो विहीमिद्धो अख्यदारोदसी भानुना भात्यन्तः इति द्वादशस्य षष्ठः। ओम् अग्नेभ्यावर्तिन्नभिमानि वर्तस्वायुषा वर्चसा प्रजया धनेन संज्ञामेधया रय्या पोषेण इति द्वादशस्य सप्तमः। ओम् अग्ने अङ्गिरः शतन्ते सन्त्वावृतः सहस्रन्त उपावृतः अधापूषस्य पोषेण पुनर्नो नष्टमाकृधि पुनर्नो रयिमाकृधि इति द्वादशस्य अष्टमः। ओम् पुनरूर्जानि वर्तस्व पुनरग्न इषायुषा पुनर्नः बाह्यम् हसः इति द्वादशस्य नवमः। ओम् सह रय्यानि वर्तस्वाग्ने पिन्वस्वधारया विश्वप्स्न्या विश्वतस्परी इति द्वादशस्य दशमः। ओम् आत्वाहार्षमन्तरभूर्ध्रुवस्तिष्ठा विचाचलीः विशस्त्वा सर्वा वैच्छन्तु मात्वद्राष्ट्रमधिभ्रशत् इति द्वादशस्य एकादशः। ओम् उदुत्तमम् वरुणपाशमस्मदवाधमम् विमध्यमम् श्रथाय अथा वयमादित्यव्रते तवानागसो अदितये स्याम इति द्वादशस्य द्वादशः। ओम् अग्ने बृहन्नुषसामूर्ध्वो अस्थान्निर्जगन्वान् तमसो ज्योतिषागात् अग्निर्भानुनारुषता स्वङ्ग आजातो विश्वासन्मान्यप्राः इति द्वादशस्य त्रयोदशः। ओम् हंसः शुचिषत् वसुरन्तरिक्षसद्धोता वेदिष दतिथिर्दुरोणसत् दृषत् वरसत् ऋतसद् व्योमसदब्जा गोजारितजा अद्रिजारितम् बृहत् इति द्वादशस्य चतुर्दशः। ओम् सीदत्वम् मातुरस्या उपस्थे विश्वान्यग्ने वयुनानि विद्वान् मयिनाम् तपसा मातृशाभिशोची रन्तरस्याम् शुक्रज्योतिर्विभाहि
इति द्वादशस्य पंचदशः। ओम अंतरग्नेरुचात्व मुखायाः सदने स्वे तस्यास्त्वं हरसा तपै जातवेदः शिवो भव इति द्वादशस्य षोडशः। ओम शिवो भूत्वा मह्यमग्ने अथोसीद शिवस्त्वं शिवाः कृत्वा दिशः सर्वाः संयोनिमिहासदः इति द्वादशस्य सप्तदशः। ओम दिवस्परि प्रथमं यज्ञे अग्नि रस्मद्वितीयं परिजात वेदाः तृतीयमप्सु नृमणा अजस्र विन्धान एनं जरते स्वाधीः इति द्वादशस्य अष्टादशः। ओम विद्माते अग्ने त्रेधात्रयाणि विद्माते धाम विभृता पुरुत्रा विद्माते नाम परमं गुहायद् विद्मातमुत्संयत आजगन्थ इति द्वादशस्य एकोनविंशः। ओम समुद्रे त्वान्निमना अप्स्वन्तर्विचक्षा ईधे दिवो अग्न ऊधन् तृतीये त्वा रजसी तस्तिवांस मपामुपस्थे महिषा अवर्धन् इति द्वादशस्य विंशः। ओम अक्रन्ददग्निस्तनयन्निवद्यौ क्षामारेरिहत् वीरुधः समैजन् सद्यो जज्ञानो विहिमिद्धो अख्यदा रोदसी भानुना भात्यन्तः इति द्वादशस्य एकविंशः। ओम श्रीणामुदारो धरुणो रयीणाम् मनीषाणाम् प्रार्पणः सोमगोपाः वसुः सोनुः सहसो अप्सु राजा विभात्यग्र उषसा निधानः इति द्वादशस्य द्वाविंशः। ओम विश्वस्य केतुर्भुवनस्य गर्भ आनोदसी अप्रिणाज्जायमानः वेणुं चिदद्रीमभिदत्परायै जनाय दग्निमयजन्तपञ्च इति द्वादशस्य त्रयोविंशः। ओम उषिक्पावको अरतिः सुमेधा मर्त्येष्वग्निरमृतो निधायी इयर्ति धूममरुषं भरिभ्रदुच्छुक्रेण शोचिषाद्यामिनक्षन् इति द्वादशस्य चतुर्विंशः। ओम दृशानो रुक्मा उर्व्याव्यद्यौ दुर्वर्षमायुः श्रियेरुचानः अग्निरमृतो अभवद्वयोभिर्यदेनं द्यौ रजनयत्सुरेताः इति द्वादशस्य पंचविंशः। ओम यस्ते अद्य कृणवद्भद्रशोचे पूपं देवघृतवन्तमग्ने प्रतं नय प्रतरं वस्यो अच्छाभिसुम्नं देवभक्तं यविष्ठ इति द्वादशस्य षड्विंशः। ओम आतं भजसौ श्रवसेष्वग्न उक्त उक्त आभजशस्य माने प्रियः सूर्ये प्रियो अग्ना भवाच्युज्जातेन विनददुज्जनित्वैः इति द्वादशस्य सप्तविंशः। ओम त्वामग्ने यजमाना अनुद्योन् विश्वावसु दधिरे वार्याणि त्वया सह द्रविणमिच्छमाना व्रजं गोमन्तमुषिजो विवव्रोः इति द्वादशस्य अष्टाविंशः। ओम अस्ताव्यग्निर्नरां सुषेवो वैश्वानर ऋषिभिः सोमगोपाः अद्वेषेद्या वा पृथिवी हुवेम देवा धत्त रयिमस्मे सुवीरम् इति द्वादशस्य एकोनत्रिंशः। ओम समिधाग्निम् दुवस्यत घृतैर्बोधयता तिथिम् आस्मिन् हव्याजुहोतन इति द्वादशस्य त्रिंशः। ओम उदुत्वा विश्वे देवा अग्ने भरन्तु चित्तिभिः सानो भवः शिवस्त्वं सुप्रतीको विभावसु इति द्वादशस्य एकत्रिंशः।
ओम प्रेदग्ने ज्योतिष्मान् याहि शिवेभिरर्चिभिस्त्वम् बृहद्भिर्भानुभिर्भासन् माहिंसीस्तन्वा प्रजाः इति द्वादशस्य द्वात्रिंशः ओम अक्रन्ददग्निस्तनयन्निवद्यौ क्षामारेरिहत् वीरुधः समैजन् सद्यो जज्ञानो विहिमिद्धो अख्यदारोदसी भानुना भात्यन्तः इति द्वादशस्य त्रयस्त्रिंशः ओम प्रप्रायमग्निर्भरतस्य शृण्वे वियत्सूर्यो न रोचते बृहद्भाः अभियः पूर्वम् ऋतनासु तस्थौ दीदाय दैव्यो अतिथिः शिवो नः इति द्वादशस्य चतुस्त्रिंशः ओम आपो देवी प्रतिगृह्णीत भस्मैतत्स्योने कृणुध्वम् सुरभा उलोके तस्मै नमन्ताम् जनयः सुपत्नीर्मातेव पुत्रम् विभृताप्स्वेनत् इति द्वादशस्य पञ्चत्रिंशः ओम अप्स्वग्ने सधिष्ठव सौषधीरनुरुध्यसे गर्भे सैजायसे पुनः इति द्वादशस्य षट्त्रिंशः ओम देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् सरस्वत्यै वाचो यन्तुर्यन्त्रिये दधामि बृहस्पतेष्ट्वा साम्राज्येनाभिषेचाम्यसौ इति नवमस्य त्रिंशः ओम अग्निरेकाक्षरेण प्राणमुदजयत्तमुज्जेष मश्विनौद्व्यक्षरेण द्विपदो मनुष्यानुदजयताम् तानुज्जेषम् विष्णुस्त्यक्षरेण ओम प्रसद्य भस्मनायोनि मपश्च पृथिवीमग्ने संसृज्य मातृभिस्त्वम् ज्योतिष्मान् पुनरासदः इति द्वादशस्य अष्टात्रिंशः ओम पुनरासद्य सदन वपश्च पृथिवीमग्ने शेषे मातुर्यथोपस्थेऽन्तरस्याम् शिवतमः इति द्वादशस्य एकोनचत्वारिंशः ओम पुनरूर्जानिवर्तस्व पुनरग्नयुषायुषा पुनर्नः पाह्यम् हसः इति द्वादशस्य चत्वारिंशः ओम सहरय्या निवर्तस्वाग्ने पिन्वस्वधारया विश्वप्स्न्य विश्वतस्परी इति द्वादशस्य एकचत्वारिंशः ओम बोधा मे अस्य वचसो यविष्ठ मंहिष्ठस्य प्रभृतस्य स्वधावः पीयति त्वो अनुत्वो गृणाति वन्दारुष्टे तन्वम् वन्दे अग्ने इति द्वादशस्य द्विचत्वारिंशः ओम सबोधि सूर्यर्मघवा वसुपते वसुदावन् युयोध्यस्मद्वेषांसि विश्वकर्मणे स्वाहा इति द्वादशस्य त्रिचत्वारिंशः ओम पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनीथयज्ञैः घृतेन त्वम् तन्वम् वर्धयस्व सत्याः सन्तु यजमानस्य कामाः इति द्वादशस्य चतुश्चत्वारिंशः ओम अपेतवीत विचसर्पतातो ये त्रस्थपुराणा ये च नूतनाः अदार्यमो वसानम् पृथिव्या अक्रन्निमम् पितरो लोकमस्मे इति द्वादशस्य पञ्चचत्वारिंशः ओम संज्ञानमसि कामधरणम् मयि ते कामधरणम् भूयात् अग्नेर्भस्मास्यग्नेः पुरेशमसि चितस्थ परिचित ऊर्ध्वचितः श्रयध्वम् इति द्वादशस्य
षट्चत्वारिंशः ओम अयं सो अग्निर्यस्मिन् सोममिन्द्रः सुतं दधे जठरे वावशानः सहस्रियं वाजमत्यं दसत्यं ससमांसं स्तूयसे जातवेदः इति द्वादशस्य सप्तचत्वारिंशः ओम अग्ने यत्ते दिवि वर्चः पृथिव्याम् यदोषधीष्वप्स्वा यजत्र येनान्तरिक्षमुर्वाततन्थ त्वेषः सभानुरर्णवो नृचक्षाः इति द्वादशस्य अष्टाचत्वारिंशः ओम अग्ने दिवो अर्णमच्छाजिगास्यच्छादेव ऊचिषे धिष्ण्याये या रोचने परस्तात् सूर्यस्य याश्चावस्तादुपतिष्ठन्त आपः इति द्वादशस्य एकोनपञ्चाशः ओम पुरेशासो अग्नयः प्रावणेभिः सजोषसः जुषन्ताम् यज्ञमद्रुहो नबीवायुषो महीः इति द्वादशस्य पञ्चाशः ओम इडामग्ने पुरुदं संसरिङ्गो शश्वत्तमं हवमानाय साध स्यान्नः सूनुस्तनयो विजावाग्ने साते सुमतिर्भूत्वस्मे इति द्वादशस्य एकपञ्चाशः ओम अयन्ते योनिर्जित्वियो यतो जातो अरोचथा तं जानन्दग्न आरोहाथानो वर्धयारयिम् इति द्वादशस्य द्विपञ्चाशः ओम चिदसि तया देवतयाङ्गिरस्वध्रुवासीद परिचिदसि तया देवतयाङ्गिरस्वध्रुवासीद इति द्वादशस्य त्रिपञ्चाशः ओम लोकं प्रीण छिद्रं प्रीणाथोऽसीद ध्रुवा त्वम् इन्द्राग्नि त्वा बृहस्पति रश्मिन् योनावशीषदन् इति द्वादशस्य चतुःपञ्चाशः ओम ता अस्य सुददोहसः सोमं श्रीणन्ति पृष्णयः जन्मन् देवानां विशस् तृष्वा रोचने दिवः इति द्वादशस्य पञ्चपञ्चाशः ओम इन्द्रं विश्वा अविमृधन् समुद्राव्यचसङ्गिराः रथीतमं रथीनां वाजानां सत्पतिं पतिम् इति द्वादशस्य षट्पञ्चाशः ओम समितं संकल्पेथं संप्रियौ रोचिष्णो सुमनस्य मानौ इषमूर्जमभिसंवसानौ इति द्वादशस्य सप्तपञ्चाशः ओम संवामनांसि संव्रता समुचित्तान्याकरम् अग्ने पुरुष्याधिपा भव त्वं न इषमूर्जम् यजमानाय धेहि इति द्वादशस्य अष्टापञ्चाशः ओम अग्ने त्वं पुरेष्यो रयिमान् पुष्टिम असि शिवाः कृत्वा दिशः सर्वाः स्वं योनिमिहासदः इति द्वादशस्य एकोनषष्टितमः ओम भवतं नः समनसौ सचेतसा वरेपसौ मा यज्ञम् शिष्टम् मा यज्ञपतिम् जातवेदसौ शिवौ भवतमद्य नः इति द्वादशस्य षष्टितमः ओम मातेव पुत्रम् पृथिवीपुरेष्य मग्निम् स्वेनावभारुखा ताम् विश्वैर्देवैर्ऋतुभिः संविदान प्रजापतिर्विश्वकर्मा विमुच्यतु इति द्वादशस्य एकषष्टितमः ओम असुर्वन्तमयजमानमिच्छ स्तेनस्येत्यामन्विहितस्करस्य अन्यमस्मन्निच्छ सात इत्या नमो देवी निर्ऋते तुभ्यमस्तु इति द्वादशस्य द्विषष्टितमः
ओम नमः सुते निर्ऋते तिग्मते जो यस्मयं विचृता बन्धमेतं यमेन त्वं यम्यासं विदानोत्तमेनाके अतिरोहयैन इति द्वादशस्य 63तमः ओम यस्यास्ते घोर आसैर्जुहोम्येषां बन्धानामवसर्जनाय यान्त्वा जनो भूमिरिति प्रमन्दते निर्ऋतिं त्वाहं परिवेद विश्वतः इति द्वादशस्य 64तमः ओम यन्ते देवी निर्ऋतिराबबन्ध पाशं ग्रीवास्ववितृत्य तन्ते विष्याम्यायुषो न मध्या नथैतं पितुमद्धिप्रसूतः नमो भूत्यै येदं चकार इति द्वादशस्य 65तमः ओम निवेशनः संगमनो वसूनां विश्वारूपाभिचष्टे शचीभिः देव इव सविता सत्यधर्मेन्द्रो न तस्थौ समरे पथीनाम् इति द्वादशस्य 66तमः ओम सीरायुजन्ति कवयो युगावितन्वते पृथक् धीरा देवेषु सुम्नया इति द्वादशस्य 67तमः ओम युनक्तसीरा वियुगातनुध्वम् कृतेयो नौ वपतेह बीजम् गिरा च सृष्टिः समरा असन्नो देदीय इत्सृण्यः पक्वमेयात् इति द्वादशस्य 68तमः ओम शुनं सुफाला विकृशन्तु भूमिम् शुनं कीनाशा अभियन्तु वाहैः सुनासीरा हविषातोषमाना सुपिप्पला ओषधिः कर्तनास्मै इति द्वादशस्य 69तमः ओम घृतेन सीता मधुना समज्जताम् विश्वैर्देवैरनुमतामरुद्भिः ऊर्जस्वती पयसा पिन्वमानास्मान् सीते पयसाभ्याववृत्स्व इति द्वादशस्य 70तमः ओम लाङ्गलं पवीरवत् सुषेवं सोमपित्सरो तदुद्वपति गामविं प्रपर्व्यै च पीवरीं प्रस्थावत् रथवाहनम् इति द्वादशस्य 71तमः ओम कामं कामदुःखे दुक्ष्व मित्राय वरुणाय च इन्द्रायाश्विभ्याम् पूष्णे प्रजाभ्य ओषधीभ्यः इति द्वादशस्य 72तमः ओम विमुच्यध्वमग्न्या देवयाना अगर्भतमसस्पारमस्य ज्योतिरापाम इति द्वादशस्य 73तमः ओम सजूरब्दो अयवोभिः सजूरुषा अरुणीभिः सजोषसा वश्विना दंसोभिः सजूसूर एतशेन सजूर्वैश्वानर इडयाघृतेन स्वाहा इति द्वादशस्य 74तमः ओम या ओषधिः पूर्वा जाता देवेभ्यस्त्रियुगं पुरा वदैनुबभ्रूणामहं शतं धामानि 7 च इति द्वादशस्य 75तमः ओम शतं वो अम्बधामानि सहस्रामुतवो रुहाः अधा शतक्रत्वो यूय विमम्बे अगनं कृता इति द्वादशस्य 76तमः ओम ओषधिः प्रतिबोधध्वम् पुष्पवतीः प्रसूवरीः अश्वा इव सजित्वरीर्वीरुधः पारयिष्णवः इति द्वादशस्य 77तमः ओम ओषधीरिति मातरस्तद्वो देवीरुपब्रुवे सदेयमश्वं गांवास आत्मानं तव पूरुष इति द्वादशस्य 78तमः ओम अश्वत्थेवो निषदनं पर्णेवो वसतिष्कृता
गोभाज इत्किलासथ यत्सदवथ पूरुषम् इति द्वादशस्य एकोनाशीतितमः। ओम यत्रौषधिः समग्मत राजानः समितामिव विप्रः स उच्यते भृशं रक्षोहामीव चातनः इति द्वादशस्य अशीतितमः। ओम अश्वावतीं सोमावती मूर्जयन्ती मुदोजसम् आवित्सि सर्वा ओषधी रस्मा अरिष्टतातये इति द्वादशस्य एकाशीतितमः। ओम उच्छुष्मा ओषधीनां गावो गोष्ठादिवेरते धनं सनिष्यन्तीनामात्मानं तव पूरुष इति द्वादशस्य द्व्यशीतितमः। ओम निष्कृतिर्नाम वो माता थो यूयं स्तनिष्कृतिः क्षीराः पतत्रिणी स्तन यदा मयति निष्कृत इति द्वादशस्य त्र्यशीतितमः। ओम अतिविश्वाः परिष्ठा स्तेन इव व्रजमक्रमो ओषधिः प्राचुच्यमुन् यत्किञ्च तन्वोरपः इति द्वादशस्य चतुरशीतितमः। ओम यदिमा वाजयन्नः वोषधीर्हस्त आदधे आत्मा यक्ष्मस्य नश्यति पुरा जीवगृभो यथा इति द्वादशस्य पञ्चाशीतितमः। ओम यस्यौषधिः प्रसर्पथाङ्गमङ्गम् परुष्परो ततो यक्ष्मम् विबाधध्व उग्रो मध्यमशीरिव इति द्वादशस्य षडशीतितमः। ओम साकं यक्ष्म प्रपत चाषेण किकिदीविना साकं वातस्य द्राज्या साकं नश्य निहाकया इति द्वादशस्य सप्ताशीतितमः। ओम अन्यावो अन्यामवत्वन्यान्यस्या उपावत ताः सर्वाः संविदाना इदं वे प्रावतावचः इति द्वादशस्य अष्टाशीतितमः। ओम याः फलिनीर्या अफला अपुष्पा याश्च पुष्पिणी बृहस्पति प्रसूता तानो मुञ्चन्त्वं हसः इति द्वादशस्य एकोननवतितमः। ओम मुञ्चन्तु मा शपथ्या दथो वरुण्यानुत अथो यमस्य पड्वीषात् सर्वस्माद्देव किल्विषात् इति द्वादशस्य नवतितमः। ओम अवपतन्तीरवदन् दिव ओषधयस्परि यञ्जीवमश्नवामहै न सरुष्याति पूरुषः इति द्वादशस्य एकनवतितमः। ओम या ओषधिः सोमराज्ञीर्बह्वीः शतविचक्षणाः तासामसि त्वमुत्तमारम् कामाय संहृदे इति द्वादशस्य द्विनवतितमः। ओम या ओषधिः सोमराज्ञीर्विष्ठिताः पृथिवीमनु बृहस्पति प्रसूता अस्यै सन्दत्तवीर्यम् इति द्वादशस्य त्रिनवतितमः। ओम याश्चेदमुपशृण्वन्ति याश्च दूरम् परागताः सर्वाः सङ्गत्य विरुतोऽस्यै सन्दत्तवीर्यम् इति द्वादशस्य चतुर्नवतितमः। ओम मावोरिषत्खनिता यस्मै चाहम् खनामिव द्विपाचतुष्पादस्माकं सर्वमस्त्वनातुरम् इति द्वादशस्य पञ्चनवतितमः। ओम ओषधयः समवदन्त सोमेन सह राज्ञ यस्मै कृणोति ब्राह्मणस्तं राजन् पारयामसि इति द्वादशस्य षण्णवतितमः। ओम नाशयित्री बलासस्यार्षस उपचितामसि अथो शतस्य यक्ष्माणाम् पाकारो रसिनाशनी
इति द्वादशस्य सप्तनवतितमः। ओम त्वाम् गन्धर्वा अखनस्त्वामिन्द्रस्त्वाम् बृहस्पतिः त्वामोषधे सोमो राजा विद्वान् यक्ष्मानमुच्यत इति द्वादशस्य अष्टनवतितमः। ओम सहस्वमे अरातीः सहस्वापृतनायतः सहस्व सर्वम् पाप्मानम् सहमानास्योषधे इति द्वादशस्य नवनवतितमः। ओम दीर्घायुस्त ओषधे खनिता यस्मै चत्वाखनाम्यः अथो त्वम् दीर्घायुर्भूत्वा शतवल्षाविरोहतात् इति द्वादशस्य शततमः। ओम त्वमुत्तमास्योषधे तव वृक्षा उपस्तय उपस्थिरस्तु सोऽस्माकम् यो अस्मा अभिदासति इति द्वादशस्य एकाधिकः शततमः। ओम मामाहिंसि जनितायः पृथिव्या यो वा दिवं सत्यधर्माव्यानट् यश्चापश्चन्द्राः प्रथमो जजान तस्मै देवाय हविषा विधेम इति द्वादशस्य द्व्यधिकः शततमः। ओम अभ्यावर्तस्व पृथिवी यज्ञेन पयसा सह वपाम् ते अग्नि ऋषितो अरोहत् इति द्वादशस्य त्र्यधिकः शततमः। ओम अग्ने यत्ते शुक्रम् यच्चन्द्रम् यत्पूतम् यच्च यज्ञियम् तद्देवेभ्यो भरामसि इति द्वादशस्य चतुरधिकः शततमः। ओम इषमूर्जमहमित आदामृतस्य योनिम् महिषस्य धाराम् आमागोषु विशत्वा तनूषु जहामि सेनी मनिरामवीवाम् इति द्वादशस्य पञ्चाधिकः शततमः। ओम अग्ने तव श्रवो वयो महिभ्राजन्ते अर्चयो विभावसो बृहद्भानो शवसा वाजमुख्यम् दधासि दाशुषे कवे इति द्वादशस्य षडधिकः शततमः। ओम पावकवर्चा शुक्रवर्चा अनुगुणवर्चा उदीयर्षिभानुना पुत्रो मातरा विचरन्नुपावसि प्रणक्षी रोदसी उभे इति द्वादशस्य सप्ताधिकः शततमः। ओम ऊर्जो नपाज्जात वेदः सुषस्तिभिर्मन्दस्त्वतीतिभिर्हितः त्वे इषस्तम् दधुर्भूरिवत्पसश्चित्रोतयो वामजाताः इति द्वादशस्य अष्टाधिकः शततमः। ओम इरज्जन्नग्ने प्रथयस्व जन्तुभिः रश्मे रायो अमर्त्य सदर्शतस्य वपुषो विराजसि त्रिणाक्षी सानसिं क्रतुम् इति द्वादशस्य नवाधिकः शततमः। ओम इष्कर्तारमध्वरस्य प्रचेतसं क्षयन्तं राधसोमः रातिं वामस्य सुभगां महीमिषम् दधासि सानसिं रयिम् इति द्वादशस्य दशाधिकः शततमः। ओम ऋतावानम् महिषम् विश्वदर्शत मग्निम् सुम्नाय दधिरे पुरो जनाः श्रुत्कर्णम् सप्रथस्तमम् त्वा गिरा दैव्यम् मानुषायुगा इति द्वादशस्य एकादशाधिकः शततमः। ओम आप्यायस्व समेतु ते विश्वतः सोमवृष्ट्यम् भवावाजस्य संगते इति द्वादशस्य द्वादशाधिकः शततमः। ओम सन्तेपयंसि समुयन्तु वाजाः संवृष्ण्यान्यभिमातिषाः आप्यायमानो अमृताय सोम दिविश्रवांस्युत्तमानि धिष्व इति द्वादशस्य त्रयोदशाधिकः शततमः।
ओम आप्यायस्व मदिन्तम सोम विश्वेभिरंशुभिः भवानः सप्रथस्तमः सखा वृधे इति द्वादशस्य चतुर्दशाधिकः शततमः। ओम आते वत्सो मनोयमत् परमाच्युत्सधस्थात् अग्ने त्वां कामया गिरा इति द्वादशस्य पंचदशाधिकः शततमः। ओम तुभ्यन्ता अंगिरस्तम विश्वाः सुक्षितयः पृथक् अग्ने कामाय ये बिरे इति द्वादशस्य षोडशाधिकः शततमः। ओम अग्निः प्रियेषु धामसु कामो भूतस्य भव्यस्य सम्राडेको विराजति इति द्वादशस्य सप्तदशाधिकः शततमः। इति श्रीमद् यजुर्वेद संहितायां द्वादशोऽध्यायः पूर्तिमगमत्।